मित्राणि नमः संस्कृताय स्वागतमस्ति भवतां भवतीनां च संस्कृत समाचारं श्रोतु साम्प्रतं समाचारं शृण्वन्तु। परिवर्तन चिंतन सम्मेलनं नवदेहली संयुक्ता एकीकरणस्य प्रयासान् प्रवर्तयितुं नवीन विचारान् उपक्रमान् सुधाराणां च जनयितुम् उद्दिश्य अग्रणीः त्रिसेवा सम्मेलनं परिवर्तन चिंतनं 9 दिनांके सोमवारे नवदेहल्याम् आयोजितम् आसीत्। रक्षा प्रमुख जनरल अनिल चौहान चर्चायाः अध्यक्षतां निरवहत्। भारतीय सशस्त्र सेनाभिः परिकल्पित भविष्यत् युद्धानां कृते सज्जतया अन्वेषणे प्रमुख परिवर्तनाय संयुक्तानाम् एकीकरणं प्रवर्तयितुम् उपक्रमाः क्रियन्ते इति रक्षा मन्त्रालयेन उक्तम्। श्रोतारः अग्रे सरामः। नास्ति अधिकारः जोधपुर भूतपूर्व प्रधानिना इंदिरा गांधी देशे अनावश्यकतया त्वरा परिस्थितिम् अघोषयत्। अतः तस्याः पौत्रस्य प्रजाप्रभुत्व विषये भाषणस्य अधिकारो नास्ति इति केन्द्र सर्वकारस्य गृह सचिव अमित शाह वर्यः सोमवासरे राहुल गान्धिं विरुन्धानः अकथयत्। देहल्यां मुख्यमन्त्रिणः बन्धनं विरुध्य विपक्ष मैत्रीकूटेन देहल्याः रामलीला क्रीडाङ्गणे प्रजाप्रभुत्वं संरक्षन्तु इति नाम्ना प्रतिभटना क्रियमाणा वर्तते। तां प्रतिभटनाम् उद्दिश्य अमित शाह वर्यः आक्रोशत्। जोधपुर नगरे संपन्ने निर्वाचन प्रचार समावेशे सः अभाषत। स्ववाचम् अनुवर्तयन् सः भ्रष्टाचारे भागिनः कारागारं नूनं प्रविशन्ति। अतः प्रतिभटनायां कियन्तः पक्षाः भागम् अवहन् इति विचारः नैव प्रमुखः। निर्वाचनस्य अनन्तरं नरेन्द्र मोदी मुहुः प्रधानी भविष्यति। मोदीं तृतीयवारं प्रधानिनं कर्तुं देशस्य नागरिकाः सज्जाः सन्ति। तृतीये अवधौ देशः विश्वस्य बृहतीम् आर्थिकताम् आप्नोति इति अभिप्रायः। श्रोतारः अग्रे सरामः। स्पर्धालवः घोषिताः। अमरावती आंध्र प्रदेशस्य 5 लोकसभा क्षेत्रेषु 14,100 विधानसभा क्षेत्रेषु च स्पर्धार्थम् अभ्यर्थिनः स्थाप्यन्ते इति आंध्र प्रदेशस्य कांग्रेस पक्ष समितेः अध्यक्षा वै एस शर्मिला अवादित्। देहल्यां पक्षस्य कार्यालये सोमवासरे कांग्रेस पक्षस्य निर्वाचन समिति सभा आयोजिता। तत्र शर्मिला वर्या भागम् अवहत्। सभायाः समनन्तरं सा वार्ताहरैः सह अभाषत। तदा सा सभायाम् अभ्यर्थिनां नामानि अपि निर्णीतानि। शीघ्रमेव तानि प्रकटिष्यन्ते। प्रथमा नामसूची शीघ्रमेव प्रकट्यते इति अवदत्। आंध्र प्रदेशे कांग्रेस पक्षः वामपक्षेण सह मैत्रीम् अभजत। मे मासस्य 13 दिनांके सकृदेव लोकसभा विधानसभायां निर्वाचनं भविता। जलाभावेन मृत्युः बहुत्र। बेंगलुरु अरण्येषु ग्रामेषु च जलाभावेन प्राणिनो म्रियमाणा दृश्यन्ते। सर्वत्र मृत्युदेवता नरी नृत्यन्ति। घर्मेण जन्तवो यमातिथयो भवन्ति। कर्नाटक राज्ये ह्यः भानुवासरे 2 गजौ मृतौ। नदीषु तटाकेषु च जलाभावेन सहस्रशो मत्स्याः मृता। दिने दिने घर्मतापो वर्धते। यदि वृष्टिः शीघ्रं न भविष्यति तर्हि नास्ति रक्षणोपायः। आजाद विरुद्ध्य मेहबूबा श्रीनगर पीडीपी स्वाभ्यर्थिनां पट्टिकां प्राकटयत्।
पीडीपी मुख्यस्था महबूबा मुफ्ती अनंत नागर रजौली लोकसभा क्षेत्राभ्यां स्पर्धिष्यति। कांग्रेस पक्षस्य पूर्वतन नायकस्य गुलाम नबी आजाद विरुद्ध निर्वाचनांगणं प्राविशत्। पीडीपी तः श्रीनगर लोकसभा क्षेत्रे बहिर्पारा बारामुल्ला क्षेत्रे फयाज मीर स्पर्धिष्येते। जम्मू प्रदेशस्य क्षेत्रद्वये कांग्रेस पक्षाय सहकारं दद्मः इति पीडीपी अवदत्। प्रिय श्रोतारः, नूतनः संवत्सरः शुभम् आतनोत्। अद्य श्री क्रोधी नाम अमर संवत्सरस्य आरम्भः। युगादि पर्व सर्वेषां जनानां जीविनां च शुभम् आतनोत् इति आशास्ते सुधर्म। क्रोधी संवत्सरे कोऽपि द्वेषो क्रोधो मा जनिष्ठ। सर्वेषाम् इष्टसिद्धिर्भूयात्। संस्कृत क्षेत्रे कार्यं कुर्वाणानां शुभं भूयो भूयो भूयात्। भारतवर्षे सर्वाः प्रजाः संस्कृतम् अधिगम्य ज्ञान विज्ञानशालिनो भूत्वा भोगेह लौकिकं सुखं पारलौकिकं च लभिष्येत्। वाल्मीकि व्यास कालिदास भाषादीनां काव्यानि पुनः पुनः पठ्यन्तां जनैः। तर्क व्याकरण मीमांसा वेदांत शास्त्राणां ज्ञानं वर्धिष्येत्। पाणिनि वररुचि पतंजलि प्रभृतीनाम् अधिषणा प्रकर्षो लोकेन सम्यक् ज्ञायताम्। प्रिय श्रोतारः, सर्वेऽपि सुखिनः सन्तु, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। प्रिय श्रोतारः, अद्यतनीया वार्ता अत्रैव समाप्यते। मिलामः पुनः अभिनव वार्ताभिः सह। श्वः तावत् मङ्गलं भवतु। जयतु संस्कृतं, जयतु भारतम्। नमो नमः।